शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दु शङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवारीशं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामळम्। वामे भूमिसुता पुरस्तु हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वाय्वादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान्। मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामळम्। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। वाल्मीकिगिरिसम्भूता रामाम्भोनिधिसङ्गता श्रीमद् रामायणी गङ्गा पुनाति भुवनत्रयम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्।
जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। अथ श्रीमद्वाल्मीकीय रामायणे अयोध्याकाण्डे 32 सर्गः। ततः शासनमाज्ञाय भ्रातुः प्रियकरं हितं गत्वा स प्रविवेशाशु सुयज्ञस्य निवेशनं तं विप्रमज्ञगारस्थं वन्दित्वा लक्ष्मणोऽब्रवीत् सखेभ्यागच्छ पश्यत्वं वेश्मदुष्करकारिणः। ततः सन्ध्यामुपास्थाय गत्वा सौमित्रिणा सह वृद्धं स प्राविशल्लक्ष्म्या रम्यं रामनिवेशनं तमागतं वेदविदं प्राञ्जलिः सीतया सह सुयज्ञम् अभिचक्राम राघवोऽग्निमिवार्चितं जातरूपमयैर्मुख्यैरङ्गदैः कुण्डलैः शुभैः सहेमसूत्रैर्मणिभिः केयूरैर्वलयैरपि अन्यैश्च रत्नैर्बहुभिः काकुत्स्थः प्रत्यपूजयत्। सुयज्ञं स तदोवाच रामः सीता प्रचोदितः हारं च हेमसूत्रं च भार्यायै सौम्यहारय रशनां चाथ सा सीता दातुमिच्छति ते सखी अङ्गदानि च चित्राणि केयूराणि शुभानि च प्रयच्छति सखी तुभ्यं भार्यायै गच्छति वनं पर्यङ्कम् अग्र्यास्तरणं नानारत्नविभूषितं तमपीच्छति वैदेही प्रतिष्ठापयितुं त्वयि। नागशत्रुञ्जयो नाम मातुलोऽयं ददौ मम तं ते निष्कसहस्रेण ददामि द्विजपुङ्गव। इत्युक्तसतुरामेण सुयज्ञः प्रतिगृह्य तत् रामलक्ष्मणसीतानां प्रयुयोजाशिषः शिवाः। अथ भ्रातरमव्यग्रं प्रियं रामः प्रियं वदं सौमित्रिं तमुवाचेदं ब्रह्मेव त्रिदशेश्वरम् अगस्त्यं कौशिकं चैव तावुभौ ब्राह्मणोत्तमौ अर्चयाहूय सौमित्रे रत्नैः सस्यमिवाम्बुभिः तर्पयस्व महाबाहो गोसहस्रेण राघव सुवर्णरजतैश्चैव मणिभिश्च महाधनैः कौसल्यां च य आशीर्भिर्भक्तः पर्युपतिष्ठति आचार्यस्तैत्तिरीयाणामभिरूपश्च वेदवित् तस्य यानं च दासीश्च सौमित्रे सम्प्रदापय कौशेयानि च वस्त्राणि यावत्तुष्यति सद्विजः सूतश्चित्ररथश्चार्यः सचिवः सुचिरोषितः तोषयैनं महार्हैश्च रत्नैर्वस्त्रैर्धनैस्तथा पशुकाभिश्च सर्वाभिर्गवां दशशतेन च ये चेमे कठकालापा बहवो दण्डमाणवाः नित्यस्वाध्यायशीलत्वान्नान्यत् कुर्वन्ति किञ्चन अलसास्वादुकामाश्च महतां चापि सम्मताः तेषामशीतियानानि रत्नपूर्णानि दापय शालिवाहसहस्रं च द्वेषते भद्रकांस्तथा व्यञ्जनार्थं च सौमित्रे
गोसहस्रमुपाकुरु मेखलीनां महासङ्घः कौसल्यां समुपस्थितः तेषां सहस्रं सौमित्रे प्रत्येकं सम्प्रदापय अम्बा यथा नो नन्देच्च कौसल्या मम दक्षिणां तथा द्विजातींस्तान् सर्वान् लक्ष्मणार्चय सर्वशः ततः पुरुषशार्दूलस्तद्धनं लक्ष्मणस्वयं यथोक्तं ब्राह्मणेन्द्राणामदाद् धनदो यथा अथाब्रवीत् बाष्पगलांस्तिष्ठतश्चोपजीविनः सप्रदाय बहुद्रव्यमेकैकस्योपजीवनं लक्ष्मणस्य च यद्वेश्म गृहं च यदिदं मम अशून्यं कार्यमेकैकं यावदागमनं मम इत्युक्त्वा दुःखितं सर्वं जनं तमुपजीविनम् उवाचेदं धनाध्यक्षं धनमानीयतां मम ततोऽस्य धनमाजह्रुः सर्व एवोपजीविनः स राशिः सुमहांस्तत्र दर्शनीयो ह्यदृश्यत ततः स पुरुषव्याघ्रस्तद्धनं सह लक्ष्मणः द्विजेभ्यो बालवृद्धेभ्यः कृपणेभ्यो ह्यदापयत् तत्रासीत् पिङ्गलो गार्ग्यस्त्रिजटो नाम वैद्विजः क्षतवृत्तिर्वने नित्यं फालकुद्दाललाङ्गली तद्वृद्धं तरुणी भार्या बालानादाय दारकान् अब्रवीद् ब्राह्मणं वाक्यं स्त्रीणां भर्ता हि देवता अपास्य फालं कुद्दालं कुरुष्व वचनं मम रामं दर्शय धर्मज्ञं यदि किञ्चिदवाप्स्यसि स भार्याया वचः श्रुत्वा शाटीमाच्छाद्य दुश्छदां स प्रातिष्ठत पन्थानं यत्र रामनिवेशनं भृग्वङ्गिरः समं दीप्त्या त्रिजटं जनसंसदि आपञ्चमाया कक्ष्याया नैतं कश्चिदवारयत् स राममासाद्य तदा त्रिजटो वाक्यमब्रवीत् निर्धनो बहुपुत्रोऽस्मि राजपुत्रमहाबल क्षतवृत्तिर्वने नित्यं प्रत्यवेक्षस्व मामिति तमुवाच ततो रामः परिहाससमन्वितं गवां सहस्रमप्येकं न च विश्राणितं मया परिक्षिपसि दण्डेन यावत्तावदवाप्स्यसे स शाटीं परितः सम्भ्रान्तः परिवेष्ट्यताम् आविध्य दण्डं चिक्षेप सर्वप्राणेन वेगतः स तीर्त्वा सरयूपारं दण्डस्तस्य कराच्युतः गोव्रजे बहुसाहस्रे पपातोक्षणसन्निधौ तं परिष्वज्य धर्मात्मा आकस्मात् सरयूतटात् आनयामास ता गावस्त्रिजटस्याश्रमं प्रति उवाच च तदा रामस्तं गार्ग्यम् अभिसान्त्वयन् मन्युर्न खलु कर्तव्यः परिहासो ह्ययं मम इदं हि तेजस्तव यद्दुरत्ययं तदेव जिज्ञासितुमिच्छता मया इमं भवानर्थमभिप्रचोदितो वृणीष्व किञ्चेदपरं व्यवस्यसि ब्रवीमि सत्येन न ते स्म यन्त्रणां धनं हि यद्यन्मम विप्रकारणात् भवत्सु सम्यक् प्रतिपादनेन मयार्जितं चैव यशस्करं भवेत् ततः स भार्यस्त्रिजटो महामुनिः गवामनीकं प्रतिगृह्य मोदितः यशोबलप्रीतिसुखोपबृंहिणीस्तदाशिषः प्रत्यवदन्महात्मनः
स चापि रामः प्रतिपूर्णपौरुषो महाधनं धर्मबलैरुपार्जितं नियोजयामास सुहृज्जने चिराद् यथार्हसम्मानवचः प्रचोदितः द्विजः सुहृद्भृत्य जनोऽथवा तदा दरिद्रभिक्षाचरणश्च यो भवेत् न तत्र कश्चिन्न बभूव तर्पितो यथार्हसम्माननदानसम्भ्रमैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 32 सर्गः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। स्वस्ति प्रजाभ्य परिपालयन्तां न्याय्येन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः। अधना सधना सन्तु जीवन्तु शरदां शतम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम्। एकैकमक्षरं प्रोक्तं महापातकनाशनम्। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं। ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम्। यन्मङ्गलं सुपर्णस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम्। मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम्। अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य यत् अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमतो विष्णोरमिततेजसः यदासीन् मङ्गलं राम तत्ते भवतु मङ्गलम्। ऋषयः सागराद्वीपा वेदालोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेत्तत्। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय।